श्रीगुरुभ्यो नमः। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अथ श्रीमद्देवी भागवत पुराणान्तर्गतमणिद्वीपवर्णनं ध्यानं। सुधाकूपारान्तस्त्रिदशतरुवाटी विलसिते मणिद्वीपे चिन्तामणिमयगृहे चित्ररुचिरे विराजन्तीमम्बां परशिवहृदि स्मेरवदनां। नरो ध्यात्वा भोगं भजति खलु मोक्षं च लभते। ब्रह्मेशाच्युतशक्राद्यैर्महर्षिभिरुपासिता जगतां श्रेयसे सास्तु मणिद्वीपाधिदेवता। व्यास उवाच। अतः परं मणिद्वीपवर्णनं शृणु सुन्दरं। यत्परं स्थानमाध्याया भुवनेस्या भवारणेः। ब्रह्मलोकादूर्ध्वभागे सर्वलोकोऽस्ति यः श्रुतः। मणिद्वीपः स एवास्ति यत्र देवी विराजते। सर्वस्मादधिको यस्मात् सर्वलोकस्ततः स्मृतः। पुरा पराम्बयैवायं कल्पितो मनसेच्छया। सर्वादौ निजवासार्थं प्रकृत्या मूलभूतया। कैलासादधिको लोको वैकुण्ठादपि चोत्तमः। गोलोकादपि सर्वस्मात् सर्वलोकोऽधिकः स्मृतः। न तत्समं त्रिलोक्यां तु सुन्दरं विद्यते क्वचित्। छत्रीभूतं त्रिजगतो भवसन्तापनाशकं। छायाभूतं तदेवास्ति ब्रह्माण्डानां तु सत्तम। बहुयोजनविस्तीर्णो गम्भीरस्तावदेव हि। मणिद्वीपस्य परितो वर्तते तु सुधोदधिः। मरुत्सङ्घट्टनोत्कीर्णतरङ्गशतसङ्कुलः। रत्नाच्छवालुकायुक्तो जशशङ्खसमाकुलः। वीचिसङ्घर्षसञ्जातलहरीकणशीतलः। नानाध्वजसमायुक्त नानापोतगतागतैः। विराजमानः परितस्त्रीरत्नद्रुमो महान्। तदुत्तरमयो धातु निर्मितो गगने ततः। सप्तयोजनविस्तीर्णः प्राकारो वर्तते महान्। नानाशस्त्रप्रहरण नानायुद्धविशारदाः। रक्षका निवसन्त्यत्र मोदमानाः समन्ततः। चतुर्द्वारसमायुक्तो द्वारपालशतान्वितः। नानागणैः परिवृतो देवी भक्तियुतैर्नृप। दर्शनार्थं समायान्ति ये देवा जगदीशितुः। तेषां गणा वसन्त्यत्र वाहनानि च तत्र हि। विमानशतसङ्घर्षघण्टास्वनसमाकुलः। हयहेषाखुराघातबदरीकृततदिम्मुखः। गणैः किलकिलारावैर्वेत्रहस्तैश्च ताडिताः। सेवका देवसङ्गानां भ्राजन्ते तत्र भूमिप। तस्मिन् कोलाहले राजन्नशब्दः केनचित् क्वचित्। कस्यचित् श्रूयतेऽत्यन्तं नानाध्वनिसमाकुले। पदे पदे मिष्टवारि परिपूर्णसरांसि च। वाटिका विविधा राजन् रत्नद्रुमविराजिताः। तदुत्तरं महासार धातुनिर्मितमण्डलः। सालोपरो महानस्ति गगनस्पर्शि यच्छिरः। तेजसा स्याच्चतगुणः पूर्वसालादयं परः। गोपुरद्वारसहितो बहुवृक्षसमन्वितः। या वृक्षजातयः सन्ति सर्वास्तास्तत्र सन्ति च। निरन्तरं पुष्पयुताः सदा फलसमन्विताः। नवपल्लवसंयुक्ताः परसौरभसङ्कुलाः। पनसा बकुला लोद्राः कर्णिकाराश्च शिंशपाः। देवदारुकाञ्चनारा आम्राश्चैव सुमेरवः। लिकुचा हिङ्गुलाश्चैला लवङ्गाः कट्फलास्तथा। पाटला मुचुकुन्दाश्च फलिन्यो जगने फलाः। तालास्तमालाः सालाश्च कङ्कोला नागभद्रकाः। पुन्नागाः पीलवः साल्वका वै कर्पूरशाकिनः। अश्वकर्ण हस्तिकर्णास्तालपर्णाश्च दाडिमाः।
गणिका बन्धुजीवाश्च जम्बीराश्च कुरण्डकाः चाम्पेया बन्धुजीवाश्च तथा वै कनकद्रुमाः कालागुरुद्रुमाश्चैव तथा चन्दनपादपाः खर्जूरायूथिकास्तालपर्ण्यश्चैव तथेक्षवः क्षीरवृक्षाश्च खदिराश्चिञ्चाभल्लातकास्तथा रुचकाः कुटजा वृक्षा बिल्ववृक्षास्तथैव च तुलसीनां वनान्येवं मल्लिकानां तथैव च इत्यादितरुजातीनां वनान्युपवनानि च नानावापि शतैर्युक्तान्येवं सन्ति दराधिप कोकिलारावसंयुक्ता गुञ्जद्भ्रमरभूषिताः निर्यासस्राविणः सर्वे स्निग्धच्छायास्तरूत्तमाः नानाऋतुभवा वृक्षा नानापक्षिसमाकुलाः नानारसस्राविणीभिर्नदीभिरतिशोभिताः पारावतशुकव्रातसारिकापक्षमारुतैः हंसपक्षसमुद्भूता वातव्रातैश्च लद्रुमम् सुगन्धग्राहि पवनपूरितं तद्वनोत्तमं सहितं हरिणीयूथैर्दावमानैरितस्ततः नृत्यद्बर्हि कदम्बस्य केकारावैः सुखप्रदैः नादितं तद्वनं दिव्यं मधुस्राविसमन्ततः कांस्यसालादुत्तरे तु ताम्रसालः प्रकीर्तितः चतुरस्रसमाकार उन्नत्या सप्तयोजनः द्वयोस्तु सालयोर्मध्ये सम्प्रोक्ता कल्पवाटिका येषां तरूणां पुष्पाणि काञ्चनाभानि भूमिप पत्राणि काञ्चनाभानि रत्नबीजफलानि च दशयोजनगन्धो हि प्रसर्पति समन्ततः तद्वनं रक्षितं राजन् वसन्तेनर्तु नानिशम् पुष्पसिंहासनासीनः पुष्पच्छत्रविराजितः पुष्पभूषाभूषितश्च पुष्पासवविघूर्णितः मधुश्रीर्माधवश्रीश्च द्वे भार्ये तस्य सम्मते क्रीडतः स्मेरवदने समस्तबककन्दुकैः अतीव रम्यं विपिनं मधुस्राविसमन्ततः दशयोजनपर्यन्तं कुसुमामोदवायुना पूरितं दिव्यगन्धर्वैः साङ्गनैर्गानलोलुपैः शोभितं तद्वनं दिव्यं मत्तकोकिलनादितं वसन्तलक्ष्मीसंयुक्तं कामिकामप्रवर्धनं ताम्रसालादुत्तरत्र सीससालः प्रकीर्तितः समुच्छ्रायः स्मृतोऽप्यस्य सप्तयोजनसङ्ख्यया सन्तानवाटिका मध्ये सालयोस्तु द्वयोर्नृप दशयोजनगन्धस्तु प्रसूनानां समन्ततः हिरण्याभानि कुसुमान्युत्फुल्लानि निरन्तरम् अमृतद्रवसंयुक्तफलानि मधुराणि च ग्रीष्मर्तुर्नायकस्तस्या वाटिकाया नृपोत्तम शुक्रश्रीश्च शुचिश्रीश्च द्वे भार्ये तस्य सम्मते सन्तापत्रस्तलोकास्तु वृक्षमूलेषु संस्थिताः नानासिद्धैः परिवृतो नानादेवैः समन्वितः विलासिनीनां वृन्दैस्तु चन्दनद्रवपङ्किलैः पुष्पमालाभूषितैस्तु तालवृन्तकराम्बुजैः प्राकारः शोभितो राजच्चीतलाम्बुनिषेविभिः सीससालादुत्तरत्राप्यारकूटमयः शुभः प्राकारो वर्तते राजन्मुनियोजनदैर्घ्यवान् हरिचन्दनवृक्षाणां वाटी मध्ये तयोः स्मृता सालयोरधिनाथस्तु वर्षर्तुर्मेघवाहनः विद्युत्पिङ्गलनेत्रश्च जीमूतकवचः स्मृतः वज्रनिर्घोषमुखरश्चेन्द्रधन्वा समन्ततः सहस्रशो वारिधारा मुञ्चन्नास्ते गणावृतः नभः श्रीश्च नभस्य श्रीः स्वरस्यारस्य मालिनी अम्बादुला निरत्निष्ठा भ्रमन्ती मेघयन्तिका वर्षयन्ती चिबुणिका वारिधारा च सम्मताः वर्षर्तोर्द्वादश प्रोक्ताः शक्तयो मदविह्वलाः नवपल्लववृक्षाश्च नवीनलतिकान्विताः हरितानि तृणान्येव वेष्टितायैर्धराखिला नदीनदप्रवाहाश्च प्रवहन्ति च वेगतः
सरांसि कलुषाम्बूनि रागिचित्तसमानि च वसन्ति देवाः सिद्धाश्च ये देवी कर्मकारिणः वापीकूपतडागाश्च ये देव्यर्थं समर्पिताः ते गणा निवसन्त्यत्र सविलासाश्च साङ्गनाः आरकूटमयादग्रे सप्तयोजनदैर्घ्यवान् पञ्चलोहात्मकः सालो मध्ये मन्दारवाटिका नानापुष्पलताकीर्णा नानापल्लवशोभिता अधिष्ठातात्र सम्प्रोक्तः शरदृतुरनामयः इषुलक्ष्मीरूर्जलक्ष्मीर्द्वे भार्ये तस्य सम्मते नानासिद्धा वसन्त्यत्र साङ्गनाः सपरिच्छदाः पञ्चलोहमयादग्रे सप्तयोजनदैर्घ्यवान् दीप्यमानो महाशृङ्गैर्वर्तते रौप्यसालकः पारिजाताटवी मध्ये प्रसूनस्तबकान्विता दशयोजनगन्धीनि कुसुमानि समन्ततः मोदयन्ति गणान् सर्वान् ये देवी कर्मकारिणः तत्राधिनाथः सम्प्रोक्तो हेमन्तर्तुर्महोज्ज्वलः सगणः सायुधः सर्वान् रागिणो रञ्जयन् नृप सहस्रीश्च सहस्यश्रीर्द्वे भार्ये तस्य सम्मते वसन्ति तत्र सिद्धाश्च ये देवी व्रतकारिणः रौप्यसालमयादग्रे सप्तयोजनदैर्घ्यवान् सौवर्णसालः सम्प्रोक्तस्तप्तहाटककल्पितः मध्ये कदम्बवाटी तु पुष्पपल्लवशोभिता कदम्बमदिराधाराः प्रवर्तन्ते सहस्रशः याभिर्निपीतपीताभिर्निजानन्दो अनुभूयते तत्राधिनाथः सम्प्रोक्तः शैशिरर्तुर्महोदयः तपः श्रीश्च तपस्य श्रीर्द्वे भार्ये तस्य सम्मते मोदमानः सहिताभ्यां वर्तते शिशिराकृतिः नानाविलाससंयुक्तो नानागणसमावृतः निवसन्ति महासिद्धा ये देवीदानकारिणः नानाभोगसमुत्पन्न महानन्दसमन्विताः साङ्गनाः परिवारैस्तु सङ्घशः परिवारिताः स्वर्णसालमयादग्रे मुनियोजनदैर्घ्यवान् पुष्परागमयः सालः कुङ्कुमारुणविग्रहः पुष्परागमयी भूमिर्वनान्युपवनानि च रत्नवृक्षालवालाश्च पुष्परागमयाः स्मृताः प्राकारो यस्य रत्नस्य तद्रत्नरचिताद्रुमाः वनभूः पक्षिणश्चैव रत्नवर्णजलानि च मण्डपा मण्डपस्तम्भाः सरांसि कमलानि च प्राकारे तत्र यद्यत् स्यात् तत्सर्वं तत्समं भवेत् परिभाषेयमुद्दिष्टा रत्नसालादिषु प्रभो तेजसा स्याल्लक्षगुणः पूर्वसालात् परो नृप दिक्पाला निवसन्त्यत्र प्रतिब्रह्माण्डवर्तिनां दिक्पालानां समष्ट्यात्मरूपाः स्फूर्जद्वरायुधाः पूर्वासायां समुत्तुङ्गशृङ्गापूरमरावती नानोपवनसंयुक्तो महेन्द्रस्तत्र राजते स्वर्गशोभा च या स्वर्गे यावती स्यात्ततोऽधिका समष्टिशतनेत्रस्य सहस्रगुणतः स्मृता ऐरावतसमारूढो वज्रहस्तः प्रतापवान् देवसेनापरिवृतो राजतेऽत्र शतक्रतुः देवाङ्गनागणयुता शची तत्र विराजते वह्निकोणे वह्निपुरी वह्निपूः सदृशी नृप स्वाहा स्वधा समायुक्तो वह्निस्तत्र विराजते निजवाहनभूषाढ्यो निजदेवगणैर्वृतः यां यासायां यमपुरी तत्र दण्डधरो महान् स्वभटैर्वेष्टितो राजन् चित्रगुप्तपुरोगमैः निजशक्तियुतो भास्वत्तनयोऽस्ति यमो महान् नैऋत्यां दिशि राक्षस्यां राक्षसैः परिवारितः खड्गधारी स्फुरन्नास्ते निरृतिर्निजशक्तियुक् वारुण्यां वरुणो राजा पाशधारी प्रतापवान् महाजशसमारूढो वारुणी मधुविह्वलः निजशक्तिसमायुक्तो निजयादो गणान्वितः
समास्ते वारुणे लोके वरुणानीरताकुलः वायुकोणे वायुलोको वायुस्तत्राधितिष्ठति वायुसाधनसंसिद्धयोगिभिः परिवारितः ध्वजहस्तो विशालाक्षो मृगवाहनसंस्थितः मरुद्गणैः परिवृतो निजशक्तिसमन्वितः उत्तरस्यां दिशि महान्यक्षलोकोऽस्ति भूमिप यक्षादिराजस्तत्रास्ते वृद्धिरुद्ध्यादिशक्तिभिः नवभिर्निधिभिर्युक्तस्तुन्दिलो धननायकः मणिभद्रः पूर्णभद्रो मणिमान्मणिकन्धरः मणिभूषो मणिस्रग्वी मणिकार्मुकधारकः इत्यादि यक्षसेनानी सहितो निजशक्तियुक् ईशानकोणे सम्प्रोक्तो रुद्रलोको महत्तरः अनर्घ्यरत्नखचितो यत्र रुद्रोऽधिदैवतं मन्युमान्दीप्तनयनो बद्धपृष्ठमहेशुधिः स्फूर्जद्धनुर्वामहस्तोऽधिजदन्वभिरावृतः स्वस्वमानैरसङ्ख्यातरुद्रैः शूलवरायुधैः विकृतास्यैः करालास्यैर्वमध्वह्निभिरास्यतः दशहस्तैः शतकरैः सहस्रभुजसंयुतैः दशपादैर्दशग्रीवैस्त्रिनेत्रैरुग्रमूर्तिभिः अन्तरिक्षचरा ये च भूमिचराः स्मृताः रुद्राध्याये स्मृता रुद्रास्तैः सर्वैश्च समावृतः रुद्राणीकोटिसहितो भद्रकाल्यादिमातृभिः नानाशक्तिसमाविष्टडामर्यादिगणावृतः वीरभद्रादिसहितो रुद्रो राजन्विराजते मुण्डमालाधरो नागवलयो नागकन्धरः व्याघ्रचर्मपरिधानो गजचर्मोत्तरीयकः चिताभस्माङ्गलिप्ताङ्गः प्रमथादिगणावृतः निनतड्डमरुद्वानैर्बदिरीकृतदिम्मुखः अट्टहासास्फोटशब्दैः सन्त्रासितनभस्थलः भूतसङ्गसमाविष्टो भूतावासो महेश्वरः ईशानदिक्पतिः सोऽयं नाम्ना चैशान एव च पुष्परागमयादग्रे कुङ्कुमारुणविग्रहः पद्मरागमयः सालो मध्ये भूश्चैव तादृशी दशयोजनवाङ्दैर्घ्ये गोपुरद्वारसंयुतः तन्मणिस्तम्भसंयुक्ता मण्डपाः शतशोऽनृप मध्ये भुवि समासीनाश्चतुष्षष्टिमिताः कलाः नानायुधधरा वीरा रत्नभूषणभूषिताः प्रत्येकलोकस्तासां तु ततल्लोकस्य नायकाः समन्तात् पद्मरागस्य परिवार्यस्थिताः सदा स्वस्वलोकजनैर्जुष्टाः स्वस्ववाहनहेतिभिः तासां नामानि वक्ष्यामि शृणुत्वं जनमेजय पिङ्गलाक्षी विशालाक्षी समृद्धिवृद्धिरेव च श्रद्धा स्वाहा स्वधा भिक्या माया संज्ञा वसुन्धरा त्रिलोकधात्री सावित्री गायत्री त्रिदशेश्वरी सुरूपा बहुरूपा च स्कन्दमाताच्युतप्रिया विमला चामला तद्वदरुणी पुनरारुणी प्रकृतिर्विकृतिः सृष्टिः स्थितिः संहृतिरेव च संध्या माता सती हंसी मर्दिका वज्रिका परा देवमाता भगवती देवकी कमलासना त्रिमुखी सप्तमुख्यन्या सुरासुरविमर्दिनी लम्बोष्टी चोर्ध्वकेशी च बहुशीर्षावृकोदरी रथरेखाह्वया पश्चाच्च शिरेखा तथा परा गगनवेगा पवनवेगा वेगा चैव ततः परम् अग्रे भुवनपाला स्यात् तत्पश्चान्मदनातुरा अनङ्गानङ्गमथना तथैवानङ्गमेखला अनङ्गकुसुमा पश्चाद्विश्वरूपा सुरादिका क्षयङ्करी भवेच्छक्तिरक्षोभ्या च ततः परम् सत्यवादिन्यथ प्रोक्ता बहुरूपा शुचिव्रता उदाराख्या च वागीशी चतुष्षष्टिमिताः स्मृताः ज्वलः जिह्वाननाः सर्वा वमन्त्यो वह्निमुल्बणम् जलं पिबामः सकलं संहारामोऽभिभावसुं पवनं स्तम्भयामोऽद्य भक्षयामोऽखिलं जगत्
इति वाचं संगिरन्ते क्रोधसंरक्तलोचनाः चापबाणधराः सर्वयुद्धायैवोत्सुकाः सदा दंष्ट्राकटकटारावैर्बधिरीकृतदिङ्मुखाः पिङ्गोर्ध्वकेश्यः सम्प्रोक्ताश्चापबाणकराः सदा शत अक्षौहिणिका सेनाप्येकैकस्याः प्रकीर्तिता एकैकशक्तेः सामर्थ्यं लक्षब्रह्माण्डनाशने शत अक्षौहिणिका सेना तादृशी नृपसप्तम किं न कुर्याज्जगत्यस्मिन् न शक्यं वक्तुमेव तत् सर्वापि युद्धसामाग्री तस्मिन् साले स्थिता मुने रथानां गणना नास्ति हयानां करिणां तथा शस्त्राणां गणना तद्वद्गणानां गणना तथा पद्मरागमयादग्रे गोमेदमणिनिर्मितः दशयोजनदैर्घ्येण प्राकारो वर्तते महान् भास्वज्जपाप्रसूनाभो मध्यभूस्तस्य तादृशी गोमेदकल्पितान्येव तद्वासि सदनानि च पक्षिणः स्तम्भवर्याश्च वृक्षावाप्यः सरांसि च गोमेदकल्पिता एव कुङ्कुमारुणविग्रहाः तन्मध्यस्था महादेव्यो द्वात्रिंशच्शक्तयः स्मृताः नानाशस्त्रप्रहरणा गोमेदमणिभूषिताः प्रत्येकलोकवासिन्यः परिवार्य समन्ततः गोमेदसाले सन्नद्धाः पिशाचवदना नृप स्वर्लोकवासिभिर्नित्यं पूजिताश्चक्रबाहवः क्रोधरक्ते क्षणाभिन्दि पचच्छिन्दिदहेति च वदन्ति सततं वाचं युद्धोत्सुकहृदन्तराः एकैकस्या महाशक्तेर्दशाक्षौहिणिका मता सेना तत्राप्येकशक्तिर्लक्षब्रह्माण्डनाशिनी तादृशीनां महासेना वर्णनीया कथं नृप रथानां नैव गणना वाहनानां तथैव च सर्वयुद्धसमारम्भस्तत्र देव्या विराजते तासां नामानि वक्ष्यामि पापनाशकराणि च विद्याह्रीपुष्टयः प्रज्ञासिनी वालीकुहुस्तथा रुद्रा वीर्या प्रभानन्दा पोषिणीरुद्धिदा शुभा कालरात्रिर्महारात्रिर्भद्रकाळी कपर्दिनी विकृतिर्दण्डिमुण्डिन्यौ सेन्दुखण्डा शिखण्डिनी निशुम्भशुम्भमथिनी महिषासुरमर्दिनी इंद्राणी चैव रुद्राणी शङ्करार्धशरीरिणी नारी नारायणी चैव त्रिशूलिन्यपि पालिनी अम्बिकाह्लादिनी पश्चादित्येवं शक्तयः स्मृताः यज्ञेताः कुपिता देव्यस्तदा ब्रह्माण्डनाशनं पराजयो न चैतासां कदाचित् क्वचिदस्ति गोमेदकमयादग्रे सद्वज्रमणिनिर्मितः दशयोजनतुङ्गोऽसौ गोपुरद्वारसंयुतः कपाटशृङ्खलाबद्धो नववृक्षसमुज्ज्वलः सालस्तन्मध्यभूम्यादिसर्वं हीरमयं स्मृतं गृहाणि वीथयो रथ्या महामार्गां गणानि च वृक्षालवालतरवः सारङ्गा अपि तादृशाः दीर्घिकाश्रेणयो वाप्यस्तडागाः कूपसंयुताः तत्र श्रीभुवनेश्वर्या वसन्ति परिचारिकाः एकैका लक्षदासीभिः सेविता मदगर्विताः तालवृन्तधराः काश्चिच्चषकाढ्यकराम्बुजाः काश्चित्ताम्बूलपात्राणि धारयन्त्योतिगर्विताः काश्चित्तच्छत्रधारिण्यश्चामराणां विधारिकाः नानावस्त्रधराः काश्चित् पुष्पकराम्बुजाः नानादर्शकराः काश्चित् कुङ्कुमलेपनं धारयन्त्यः कज्जलं च सिन्धूरचषकम्पराः काश्चिच्चित्रकनिर्मात्र्यः पादसंवाहने रताः काश्चित्तु भूषाकारिण्यो नानाभूषाधराः पराः पुष्पभूषणनिर्मात्र्यः पुष्पशृङ्गारकारिकाः नानाविलासचतुरा बह्व्य एवं विधाः पराः निबद्धपरिधानीया युवत्यः सकला अपि
देवी कृपालेशवशात्तुच्छीकृतजगत्त्रयाः एतादूत्यः स्मृता देव्यः शृङ्गारमदगर्विताः तासां नामानि वक्ष्यामि शृणु मे नृप सत्तम अनङ्गरूपा प्रथमाप्यनङ्गमदना परा तृतीया तु ततः प्रोक्ता सुन्दरी मदनातुरा ततो भुवनवेगा स्यात् तथा भुवनपालिका स्यात् सर्वशिशिरानङ्गवदनानङ्गमेखला विद्युद्दामसमानाङ्ग्यः क्वणत्काञ्चीगुणान्विताः रणन्मञ्जीरचरणा बहिरन्तरितस्ततः धावमानास्तु शोभन्ते सर्वा विद्युल्लतोपमाः कुशलाः सर्वकार्येषु वेत्रहस्ताः समन्ततः अष्टदिक्षु तथैतासां प्राकाराद्बहिरेव च सदनानि विराजन्ते नानावाहनहेतिभिः वज्रसालादग्रभागे सालो वैदूर्यनिर्मितः दशयोजनतुङ्गोऽसौ गोपुरद्वारभूषितः वैदूर्यभूमिः सर्वापि गृहाणि विविधानि च वीथ्यो रथ्या महामार्गाः सर्वे वैदूर्यनिर्मिताः वापीकूपतडागाश्च स्रवन्तीनां तटानि च बालुका चैव सर्वापि वैदूर्यमणिनिर्मिता तत्राष्टदिक्षु परितो ब्रह्म्यादीनां च मण्डलं निजैर्गणैः परिवृतं भ्राजते नृपसत्तम प्रतिब्रह्माण्डमातॄणां ताः समष्टय ईरिताः ब्राह्मी माहेश्वरी चैव कौमारी वैष्णवी तथा वाराही च तथेन्द्राणि चामुण्डाः सप्तमातरः अष्टमी तु महालक्ष्मीर्नाम्ना प्रोक्तास्तु मातरः ब्रह्मरुद्रादिदेवानां समाकारास्तुताः स्मृताः जगत्कल्याणकारिण्यः स्वस्वसेना समावृताः तत्सालस्य चतुर्द्वार्षु वाहनानि महेशितुः सज्जानि नृपते सन्ति सालङ्काराणि नित्यशः दन्तिनः कोटिशो वाहाः कोटिशः शिबिकास्तथा हंसाः सिंहाश्च गरुडा मयूरा वृषभास्तथा तैर्युक्ताः स्यन्दनास्तद्वत्कोटिशो नृपनन्दन पार्ष्णिग्राहसमायुक्ता ध्वजैराकाशचुम्बिनः कोटिशस्तु विमानानि नानाचिह्नान्वितानि च नानावादित्रयुक्तानि महाध्वजयुतानि च वैदूर्यमणिसालस्याप्यग्रे सालः परः स्मृतः दशयोजनतुङ्गोऽसा विन्द्रनीलास्मनिर्मितः तन्मध्यभूस्तथा वीथ्यो महामार्गा गृहाणि च वापीकूपतडागाश्च सर्वे तन्मणिनिर्मिताः तत्र पद्मं तु सम्प्रोक्तं बहुयोजनविस्तृतं षोडशारं दीप्यमानं सुदर्शनमिवापरं तत्र षोडशशक्तीनां स्थानानि विविधानि च सर्वोपस्करयुक्तानि समृद्धानि वसन्ति तासां नामानि वक्ष्यामि शृणु मे नृप सप्तम कराली विकराली च तथोमा च सरस्वती श्रीदुर्गोषा तथा लक्ष्मीः श्रुतिश्चैव स्मृतिर्धृतिः श्रद्धा मेधा मतिः कान्तिरार्या षोडशशक्तयः नीलजीमूतशङ्काशाः करवालकराम्बुजाः समाः खेटकधारिण्यो युद्धोपक्रान्तमानसाः सेनान्यः सकला एताः श्रीदेव्या जगदीशितुः प्रतिब्रह्माण्डसंस्थानां शक्तीनां नायिकाः स्मृताः ब्रह्माण्डक्षोभकारिण्यो देवी शक्त्युपबृंहिताः नानारथसमारूढा नानाशक्तिभिरन्विताः एतत् पराक्रमं वक्तुं सहस्रास्योऽपि न क्षमः इन्द्रनीलमहासालादग्रे तु बहुविस्तृतः मुक्ताप्राकारवुदितो दशयोजनदैर्घ्यवान् मध्यभूः पूर्ववत् प्रोक्ता तन्मध्येऽष्टदलाम्बुजं मुक्तामणिगणाकीर्णं विस्तृतं तु सकेसरं तत्र देवी समाकारा देव्यायुधधराः सदा सम्प्रोक्त
युक्ता अष्टमन्त्रिण्यो जगद्वार्ता प्रबोधिकाः देवी समानभोगास्ता इंगितज्ञास्तु पंडिताः कुशलाः सर्वकार्येषु स्वामिकार्यपरायणाः देव्यभिप्रायबोध्यस्ताश्चतुरा अतिसुन्दराः नानाशक्तिसमायुक्ताः प्रतिब्रह्माण्डवर्तिनां प्राणिनां ताः समाचारं ज्ञानशक्त्या विदन्ति च तासां नामानि वक्ष्यामि मत्तः शृणु नृपोत्तम अनङ्गकुसुमा प्रोक्ताप्यनङ्गकुसुमातुरा अनङ्गमदना तद्वदनङ्गमदनातुरा भुवनपाला गगनवेगा चैव ततः परम् शशिरेखा च गगनरेखा चैव ततः परम् पाशाङ्कुशवराभीतिधरा अरुणविग्रहाः विश्वसम्बन्धिनीं वार्तां बोधयन्ति प्रतिक्षणं मुक्तासालादग्रभागे महामारकतो परः सालोत्तमः समुद्दिष्टो दशयोजनदैर्घ्यवान् नानासौभाग्यसंयुक्तो नानाभोगसमन्वितः मध्यभूस्तादृशी प्रोक्ता सदनानि तथैव च षट्कोणमत्र विस्तीर्णं कोणस्तादेवताः शृणु पूर्वकोणे चतुर्वक्त्रो गायत्री सहितो विधिः कुण्डिकाक्षगुणाभीति दण्डायुधधरः परः तदायुधधरा देवी गायत्री परदेवता वेदाः सर्वे मूर्तिमन्तः शास्त्राणि विविधानि च स्मृतयश्च पुराणानि मूर्तिमन्ति वसन्तिः ये ब्रह्म विग्रहाः सन्ति गायत्री विग्रहाश्च ये व्याहृतीनां विग्रहाश्च ते नित्यं तत्र सन्तिः रक्षः कोणे शङ्खचक्र गदाम्बुजकराम्बुजा सावित्री वर्तते तत्र महाविष्णुश्च तादृशः ये विष्णुविग्रहाः सन्ति मत्स्यकूर्मादयोऽखिलाः सावित्री विग्रहा ये च ते सर्वे तत्र सन्तिः वायुकोणे परस्वक्षमालाभयवरान्वितः महारुद्रो वर्ततेऽत्र सरस्वत्यपि तादृशी ये तु रुद्रभेदाः स्युर्दक्षिणास्यादयो नृप गौरीभेदाश्च ये सर्वे ते तत्र निवसन्तिः चतुष्षष्ट्यागमा ये चान्येऽप्यागमाः स्मृताः ते सर्वे मूर्तिमन्तश्च तत्रैव निवसन्तिः अग्निकोणे रत्नकुम्भं तथा मणिकरण्डकं दधानो निजहस्ताभ्यां कुबेरो धनदायकः नानावीथीसमायुक्तो महालक्ष्मीसमन्वितः देव्या निधिपतिस्त्वास्ते स्वगुणैः परिवेष्टितः वारुणे तु महाकोणे मदनोरतिसंयुतः पाशाङ्कुशधनुर्बाणधरो नित्यं विराजते शृङ्गारामूर्तिमन्तस्तु तत्र सन्निहिताः सदा ईशानकोणे विघ्नेशो नित्यं पुष्टिसमन्वितः पाशाङ्कुशधरो वीरो विघ्नहर्ता विराजते विभूतयो गणेशस्य याः सन्ति नृपोत्तम ताः सर्वा निवसन्त्यत्र महैश्वर्यसमन्विताः प्रतिब्रह्माण्डसंस्थानां ब्रह्मादीनां समष्टयः ये ते ब्रह्मादयः प्रोक्ताः सेवन्ते जगदीश्वरीं महामारकतस्याग्रे शतयोजनदैर्घ्यवान् प्रवालसालोऽस्त्यपरः कुङ्कुमारुणविग्रहः मध्यभूस्तादृशी प्रोक्ता सदनानि च पूर्ववत् तन्मध्ये पञ्चभूतानां स्वामिन्यः पञ्च सन्ति च हृल्लेखा गगनारक्ता चतुर्थी तु करालिका महोच्चुष्मा पञ्चमी च पञ्चभूतसमप्रभाः पाशाङ्कुशवराभीतिधारिण्योमितभूषणाः देवी समानवेषाढ्या नवयौवनगर्विताः प्रवालशालादग्रे तु नवरत्नविनिर्मितः बहुयोजनविस्तीर्णो महाशालोऽस्ति भूमिप तत्र चाम्नाय देवीनां सदनानि बहून्यपि नवरत्नमयान्येव तडागाश्च सरांसि च श्रीदेव्या ये अवताराः स्युस्ते तत्र निवसन्ति
महाविद्या महाभेदाः सन्ति तत्रैव भूमिप निजावरणदेवीभिर्निजभूषणवाहनैः सर्वदेव्यो विराजन्ते कोटिसूर्यसमप्रभाः सप्तकोटिमहामन्त्रदेवताः सन्ति तत्र हि नवरत्नमयादग्रे चिन्तामणिगृहं महत् तत्रत्यं वस्तुमात्रं तु चिन्तामणिविनिर्मितं सूर्योद्गारोपलैस्तद्वच्चन्द्रोद्गारोपलैस्तथा विद्युत्प्रभोपलैः स्तम्भाः कल्पितास्तु सहस्रशः येषां प्रभाभिरन्तस्तं वस्तु किञ्चिन्न दृश्यते तदेव देवी सदनं मध्यभागे विराजते सहस्रस्तम्भसंयुक्ताश्चत्वारस्तेषु मण्डपाः शृङ्गारमण्डपश्चैको मुक्तिमण्डप एव च ज्ञानमण्डपसंज्ञस्तु तृतीयः परिकीर्तितः एकान्तमण्डपश्चैव चतुर्थः परिकीर्तितः नानावितानसंयुक्ता नानाधूपैस्तु धूपिताः कोटिसूर्यसमाः कान्त्या भ्राजन्ते मण्डपाः शुभाः तन्मण्डपानां परितः काश्मीरवनिका स्मृता मल्लिकाकुन्दवनिका यत्र पुष्कलकाः स्थिताः असङ्ख्याता मृगमदैः पूरितास्त्रत्सवानृप महापद्माटवी तद्वद्रत्नसोपाननिर्मिता सुधारसेन सम्पूर्ण गुञ्जन्मत्तमधुव्रता हंसकारण्डवाकीर्ण गन्धपूरितदिक्तटा वनिकानां सुगन्धैस्तु मणिद्वीपं सुवासितं शृङ्गारमण्डपे देव्यो गायन्ति विविधैः स्वरैः सभासदो देववरा मध्ये श्रीजगदम्बिका मुक्तिमण्डपमध्ये तु मोचयत्यनिशं शिवा ज्ञानोपदेशं कुरुते तृतीये नृपमण्डपे चतुर्थमण्डपे चैव जगद्रक्षाविचिन्तनं मन्त्रिणी सहिता नित्यं करोति जगदम्बिका चिन्तामणिगृहे राजं शक्तितत्त्वात्मकैः परैः सोपानैर्दशभिर्युक्तो मञ्चकोऽप्यधिराजते ब्रह्मा विष्णुश्च रुद्रश्च ईश्वरश्च सदाशिवः ये ते मञ्चखुराः प्रोक्ताः फलकस्तु सदाशिवः तस्योपरि महादेवो भुवनेशो विराजते या देवी निजलीलार्थं द्विधा भूता बभूवः सृष्ट्यादौ तु स एवायं तदर्धाङ्गो महेश्वरः कन्दर्पदर्पनासो यत्कोटिकन्दर्पसुन्दरः पञ्चवक्त्रस्त्रिनेत्रश्च मणिभूषणभूषितः हरिणाभीतिपरशून्वरं च निजबाहुभिः दधानः षोडशाब्दोऽसौ देवः सर्वेश्वरो महान् कोटिसूर्यप्रतीकाशश्चन्द्रकोटिसुशीतलः शुद्धस्फटिकशङ्काशस्त्रिनेत्रः शीतलद्युतिः वामाङ्के सन्निषण्णास्यद्देवी श्रीभुवनेश्वरी नवरत्नगणाकीर्णकाञ्चीदामविराजिता तप्तकाञ्चनसन्नद्धवैदूर्याङ्गदभूषणा कनच्छ्रीचक्रताटङ्कविटङ्कवदनाम्बुजा ललाटकान्तिविभव विजिदार्धसुधाकरा बिम्बकान्तितिरस्कारिरधच्छदविराजिता लसत्कुङ्कुमकस्तूरी तिलकोद्भासितानन दिव्यचूडामणिस्फारचञ्चन्द्रकसूर्यका उद्यत्कविसमस्वच्छ नासाभरणभासुरा चिन्ताकलम्बितस्वच्छ मुक्तागुच्छविराजिता पाटीरपङ्ककर्पूरकुङ्कुमालङ्कृतस्थनी विचित्रविविधाकल्पा कम्बुशङ्काशकन्धरा दाडिमीफलबीजाभदन्तपङ्क्तिविराजिता अनर्घ्यरत्नघटितमुकुटाञ्चितमस्तका मत्तालिमाला विलसदलकाढ्यमुखाम्बुजा कलङ्ककार्ष्यनिर्मुक्तशरच्चन्द्रनिभानना जाह्नवी सलिलावर्तशोभिनाभिविभूषिता माणिक्यशकलाबद्ध मुद्रिकाङ्गुलिभूषिता पुण्डरीकदलाकारनयनत्रयसुन्दरी कल्पिताच्छ महारागपद्मरागोज्ज्वलप्रभा रत्नकिङ्किणिकायुक्तरत्नकङ्कणशोभिता
मणिमुक्तासरापारलसत्पदकसन्ततिः रत्नाङ्गुलिप्रविदतप्रभाजाललसत्करा कञ्चुकीगुम्फितापार नानारत्नततिद्युतिः मल्लिकामोदिधम्मिल्ल मल्लिकालिसरावृता सुवृत्तनिबिडोत्तुङ्गकुचभारालसा शिवा वरपाशाङ्कुशाभीतिलसद्बाहुचतुष्टया सर्वशृङ्गारवेषाढ्या सुकुमाराङ्गवल्लरी सौन्दर्यधारा सर्वस्वा निर्व्याजकरुणामयी निजसंलापमाधुर्यविनिर्भर्त्सितकच्छपि कोटिकोटिरवीन्दूनां कान्तिं या बिभ्रती परा नानासखीभिर्दासीभिस्तथा देवाङ्गनादिभिः सर्वाभिर्देवताभिस्तु समन्तात्परिवेष्टिता इच्छाशक्त्या ज्ञानशक्त्या क्रियाशक्त्या समन्विता लज्जा तुष्टिस्तथा पुष्टिः कीर्तिः कान्तिः क्षमादया बुद्धिर्मेधा स्मृतिर्लक्ष्मीर्मूर्तिर्मत्योऽङ्गनाः स्मृताः जया च विजया चैवाप्यजिता चापराजिता नित्या विलासिनी दोग्ध्री त्वघोरा मङ्गलानवा पीठशक्तय एतास्तु सेवन्ते यां पराम्बिकां यस्यास्तु पार्श्वभागे स्तो निधीतौ शङ्खपद्मकौ नवरत्नमहानद्यस्तथा वैकाञ्चनस्रवाः सप्तधातुवहानद्यो निधिभ्यां तु विनिर्गताः सुधासिन्ध्वन्तगामिन्यस्ताः सर्वान्नृपसत्तम सा देवी भुवनेशानी तद्वामाङ्के विराजते सर्वेशत्वं महेशस्य यत्सङ्गादेव नान्यथा चिन्तामणिगृहस्यास्य प्रमाणं शृणु भूमिप सहस्रयोजनायामं महान्तस्तत् प्रचक्षते तदुत्तरे महाशालाः पूर्वस्माद् द्विगुणाः स्मृताः अन्तरिक्षगतं त्वे तन्निराधारं विराजते संकोचश्च विकासश्च जायतेऽस्य निरन्तरं पटवत्कार्यवशतः प्रलये सर्जने तथा शालानां चैव सर्वेषां सर्वकान्तिपरावधि चिन्तामणिगृहं प्रोक्तं यत्र देवी महोमयी ये ये उपासकाः सन्ति प्रतिब्रह्माण्डवर्तिनः देवेषु नागलोकेषु मनुष्येष्वितरेषु च श्रीदेव्यास्ते च सर्वेऽपि व्रजन्त्यत्रैव भूमिप देवी क्षेत्रे ये त्यजन्ति प्राणान् देव्यर्चने रताः ते सर्वे यान्ति तत्रैव यत्र देवी महोत्सवा घृतकुल्या दुग्धकुल्या दधिकुल्या मधुस्रवाः स्यदन्ति सरितः सर्वास्तथामृतवहाः पराः द्राक्षारसवहाः काश्चिज्जम्बूरसवहाः पराः आम्रेक्षुरसवाहिन्यो नद्यस्तास्तु सहस्रशः मनोरथफलावृक्षा वाप्यः कूपास्तथैव च यथेष्टपानफलदानन्यूनं किञ्चिदस्ति न रोगफलितं वापि जरा वापि कदाचन न चिन्ता न च मात्सर्यं कामक्रोधादिकं तथा सर्वे युवानः सस्त्रीकाः सहस्रादित्यवर्चसः भजन्ति सततं देवीं तत्र श्रीभुवनेश्वरीं केचित्स लोकतापन्नाः केचित् सामीप्यतां गताः सरूपतां गताः केचित् साश्रितां च परे गताः यास्तु देवतास्तत्र प्रतिब्रह्माण्डवर्तिनां समष्टयः स्थितास्तास्तु सेवन्ते जगदीश्वरीं सप्तकोटिमहामन्त्रा मूर्तिमन्त उपासते महाविद्याश्च सकलाः साम्यावस्थात्मिकां शिवां कारणब्रह्मरूपां तां मायाशबलविग्रहाम् इत्थं राजन्मया प्रोक्तं मणिद्वीपं महत्तरं न सूर्यचन्द्रौ नो विद्यत्कोटयोऽग्निस्तथैव च ये तस्य भासा कोट्यंशो नापि ते समाः क्वचिद्विद्रुमशङ्काशं क्वचिन्मरकतच्छवी विद्युद्भानुसमच्छायं मध्यसूर्यसमं क्वचित् विद्युत्कोटिमहाधारा सारकान्तिततं क्वचित्
क्वचित् सिन्दूरनीलेन्द्रमाणिक्यसदृशच्छवि हीरसारमहागर्भदगद्धगितदिक्तटं कान्त्या दावानलसमं तप्तकाञ्चनसन्निभं क्वचिच्चन्द्रोपलोद्गारं सूर्योद्गारं च कुत्रचित् रत्नशृङ्गिसमायुक्तं रत्नप्राकारगोपुरं रत्नपत्रैरत्नफलैर्वृक्ष्यैश्च परिमण्डितं नृत्यन्मयूरसङ्घैश्च कपोतर्णितोज्ज्वलं कोकिलाकाकलीलापैः सुकलापैश्च शोभितं सुरम्यरमणीयाम्बुलक्षावधि सरोवृतं तन्मध्यभागविलसद्विकचद्रत्नपङ्कजैः सुगन्धिभिः समन्तात्तु वासितं शतयोजनं मन्दमारुतसम्भिन्नचलद्रुमसमाकुलं चिन्तामणिसमूहानां ज्योतिषा वितताम्बरं रत्नप्रभाभिरभिदो धगद्धगितदिक्तटं वृक्षव्रातमहागन्धवातव्रातसुपूरितं धूपधूपायितं राजन्मणिदीपायुतोज्ज्वलं मणिजालकसच्छिद्रतरलोदरकान्तिभिः दिग्मोहजनकं चैतद्दर्पणोदरसंयुतम् ऐश्वर्यस्य समग्रस्य शृङ्गारस्याखिलस्य च सर्वज्ञतायाः सर्वायास्तेजसश्चाखिलस्य वै पराक्रमस्य सर्वस्य सर्वोत्तमगुणस्य च सकला या दयायाश्च समाप्तिरिह भूपते राज्ञ आनन्दमारभ्य ब्रह्मलोकान्तभूमिषु आनन्दाये स्थिताः सर्वे ते त्रैवान्तर्भवन्ति इति ते वर्णितं राजन्मणिद्वीपं महत्तरं महादेव्याः परं स्थानं सर्वलोकोत्तमोत्तमम् एतस्य स्मरणात् सद्यः सर्वं पापं विनश्यति प्राणोत्क्रमणसन्धौ तु स्मृत्वा तत्रैव गच्छति अध्यायपञ्चकं त्वे तत्पठेन्नित्यं समाहितः भूतप्रेतपिशाचादिबाधा तत्र भवेन्नहि नवीनगृहनिर्माणे वास्तुयागे तथैव च पठितव्यं प्रयत्नेन कल्याणं तेन जायते इति श्रीमद्देवी भागवते महापुराणे अष्टादशसाहस्र्यां संहितायां 12स्कन्धे मणिद्वीपवर्णनं नाम दशम एकादश द्वादशोऽध्यायः यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देवी वाग्देवी नमोऽस्तु ते। ॐ शान्तिः शान्तिः शान्तिः।